नमस्कार विश्व गुरुदीप आश्रम शोध संस्थान से पर्यावरण दिवसीय कार्यक्रम बता सर्वेश स्वागत वर्त आज के इस पर्यावरण दिवस पर हमारे शोध संस्थान के प्रोफेसर मार्गदर्शक आदरणीय रामदेव साहूजी द्वारा रचित पर्यावरण दिवस पर हरितम राजस्थानम इस गीत का प्रस्तुतिकरण कर रहे हैं जग जगकमनीय हरित राजस्थ ललित ललाम कलित कलाभम दिव्यशत प्राणागारम हरित राजस्थ हरितं राजस्थानं रविसमतेजोमयमिह भव्यं दयितं कालं। शशिशमशीतं रजनिमुखं यन्नियतं सायं कालं सुमधुरगीतैर्धवलयशोभि शुभ्रं पूतात्मानं जय जय शब्दैर्ध्वनितं ममलं भो वीरपुरुषगुणगानं हरितं राजस्थानं हरितं राजस्थानं जयनगरीयं जगविख्याता लोकं, नियमितरागं प्रतिपदयागं युगलैयुक्तात्मानं मरुधरणी याति विरामं विभवविभावैर्विगलत भावम् भूमितले महिमानं हरितं राजस्थानं हरितं राजस्थानं प्रकृतिनिपुनीतं रेणुरजोभिर्ललितं मृदुलास्तरणं सुरनरमुनिजनक्रीडागारं तीर्थस्थलैरभिरामम् विद्यकलाकुशलताख्यातैरितिवृत्तैकनकाभं विविधादर्शैर्गरिमसुपूर्णं नित्यं संस्मरणीयं हरितं राजस्थानं हरितं राजस्थानम् मेदपाटधरणी रमणीया गरिमानं कथयति पराक्रम गाथा शौर्यपराक्रमगाथा शूराणामविरामं खगमृगतरुतरणी स्वरकथितं व्रतममूत्रपुराणम् विविधप्रताप्रपातडागसरोवरवापि कूपकलापं हरितं राजस्थानं हरितं राजस्थानं मत्स्याञ्चले शिरस्कारम्यं रम्यम् आभानेरं रणथं भोरे अभयारण्यम् हरतिदयी काम गंगानगरे स श्यामल जेसल मेरे स्वर्ण दुर्गवी शतनुते महिमान अतिरा हम राजस्थ हरिम राजस्थान जनांदोलने जगवीख्याता अमृतामृत पानम कृत्वा मन्ने शक्ति रूपिणी प्रकृति संगमालानम कटिबद्धारक्षितुं मिह कालम करकृत भूरि करालम पर्यावरण सुरक्षा हेतु तो यत्र कृतं बलिदानं हरितं राजस्थानम् अतिरमणीयं जगकमनीयं हरितं राजस्थानं ललितललामं कलितकलाभं द्विशतप्राणागारं हरितं राजस्थानम् हरितं राजस्थानं धन्यवादः